हरिः ॐ सहस्रशीर्षं देवं सहस्रशीर्षं देवं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वाक्षं विश्वशम्भुवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं विश्वं नारायणं विश्वं नारायणं देवमक्षरं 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 परमं पदं परमं पदं परमं पदं विश्वतः परमान्नित्यं विश्वतः परमान्नित्यं विश्वतः परमान्नित्यं विश्वं नारायणगुं विश्वं नारायणगुं विश्वं नारायणगुं हरिं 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 विश्वमेवेदं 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 पुरुषः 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 तद्विश्वमुपजीवति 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 पतिं विश्वस्यात्मे पतिं विश्वस्यात्मे पतिं विश्वस्यात्मे स्वरगुं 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 शाश्वतगुं शिवमच्युतं शाश्वतगुं शिवमच्युतं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं नारायणं महाज्ञेयं नारायणं महाज्ञेयं विश्वात्मानं परायणं विश्वात्मानं परायणं विश्वात्मानं परायणं नारायणपरो नारायणपरो ज्योतिर्नारायणपरो ज्योतिर् आत्मा नारायणः परः आत्मा नारायणः परः आत्मा नारायणः परः नारायणपरं ब्रह्मा नारायणपरं ब्रह्मा नारायणपरं ब्रह्मा तत्त्वं नारायणः परः तत्त्वं नारायणः परः तत्त्वं नारायणः परः नारायणपरो ध्याता नारायणपरो ध्याता नारायणपरो ध्याता ज्ञानं नारायणः परः ज्ञानं नारायणः परः ज्ञानं नारायणः परः यच्च किञ्चित् यच्च किञ्चित् यच्च किञ्चित् जगत्सर्वं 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 दृश्यते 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 श्रूयतेऽपि वा श्रूयतेऽपि वा श्रूयतेऽपि वा अन्तर्बहिश्च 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 तत्सर्वं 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 व्याप्य नारायणस्थितः व्याप्य नारायणस्थितः व्याप्य नारायणस्थितः अनन्तमव्ययं कविः
कविगुम् अनन्तमव्ययं कविगुम् अनन्तमव्ययं कविगुम् समुद्रेन्तम् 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 विश्वशम्भुवम् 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 पद्मकोशप्रतीकाशकम् पद्मकोशप्रतीकाशगुम् पद्मकोशप्रतीकाशगुम् हृदयं चाप्यधोमुखम् हृदयं चाप्यधोमुखम् हृदयं चाप्यधोमुखम् अधो निष्ट्यावितस्त्यान्ते अधो निष्ट्यावितस्त्यान्ते अधो निष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति नाभ्यामुपरितिष्ठति नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति ज्वालमालाकुलं भाति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् विश्वस्यायतनं महत् विश्वस्यायतनं महत् सन्ततं शिलाभिस्तु सन्ततगुं शिलाभिस्तु सन्ततगुं शिलाभिस्तु लम्बत्याकोशसन्निभम् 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 तस्यान्ते सुशिरगुम् दस्यान्ते सुशिरगुम् दस्यान्ते सुशिरगुम् सूक्ष्मम् सूक्ष्मं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्मिन् सर्वं प्रतिष्ठितं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानज्ञः तस्य मध्ये महानज्ञस्तस्य मध्ये महानज्ञः विश्वार्चिर्विश्वतो मुखः विश्वार्चिर्विश्वतो मुखः विश्वार्चिर्विश्वतो मुखः स्वाग्रभग्विभजन् तिष्ठन् स्वग्रभग्विभजन् तिष्ठन् स्वग्रभग्विभजन् तिष्ठन् नाहारमजरः कविः नाहारमजरः कविः नाहारमजरः कविः तिर्यगोर्ध्वमधः सायि तिर्यगोर्ध्वमदः सायि तिर्यगोर्ध्वमदः सायि रश्मयस्तस्य सन्तता रश्मयस्तस्य सन्तता रश्मयस्तस्य सन्तता सन्तापयति स्वं देहा सन्तापयति स्वं देहा सन्तापयति स्वं देहा मा पादतलमस्तकः मा पादतलमस्तकः मा पादतलमस्तकः तस्य मध्ये वह्निशिखा तस्य मध्ये वह्निशिखा तस्य मध्ये वह्निशिखा अनीयो ऊर्ध्वा व्यवस्थितः अनीयो ऊर्ध्वा व्यवस्थितः अनीयो ऊर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था नीलतो यदमध्यस्था नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा विद्युल्लेखेव भास्वरा विद्युल्लेखेव भास्वरा नीवा
क्लीताभास्वत्यनुपमा क्लीताभास्वत्यनुपमा तस्या शिखाया मध्ये तस्या शिखाया मध्ये तस्या शिखाया मध्ये परमात्मा व्यवस्थितः परमात्मा व्यवस्थितः परमात्मा व्यवस्थितः सब्रह्म शिवा सब्रह्म शिवा सब्रह्म शिवा हरिश्चेन्द्र सहरिश्चेन्द्र सहरिश्चेन्द्र साक्षरः परमस्वराट् सोऽक्षर परमस्वराट् सोऽक्षर परमस्वराट् आदित्यो वा आदित्यो वा आदित्यो वा एष एतन्मण्डलम् येष एतन्मण्डलं येष एतन्मण्डलं तपति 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 तत्र तारुचः तत्र तारुचः तत्र तारुचः तद्रुजामण्डलगुम् तद्रुजामण्डलगुं तद्रुजामण्डलगुं सरुचां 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 लोकोधयां लोकोदया लोकोदया एष एतस्मिन् येष एतस्मिन् येष एतस्मिन् मण्डले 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 अर्चिर्दीप्यते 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 तानि सामानि तानि सामानि तानि सामानि ससाम्नां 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 लोकोधया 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 एष एतस्मिन् येष एतस्मिन् येष एतस्मिन् मण्डलेर्चिषि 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 पुरुषस्तानि यजोगंषि पुरुषस्तानि यजोगुंषि पुरुषस्तानि यजोगुंषि स यजुषा मण्डलगुम् सयजुषा मण्डलगुं सयजुषा मण्डलगुं सयजुषां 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 लोकस्यैषा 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 त्रय्येव विद्यातपते त्रय्येव विद्यातपति त्रय्येव विद्यातपति य एषो य एषो य एषो अन्तरादित्ये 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 हिरण्मयः पुरुषः हिरण्मयः पुरुषः हिरण्मयः पुरुषः आदित्यो वै आदित्यो वै आदित्यो वै तेज ओजो बलम् तेज ओजो बलं तेज ओजो बलं यशश्चक्षुश्रोत्रमात्मा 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 मनोमन्यर्मनर्मृत्युर्मनोमन्यर्मनर्मृत्युर् सत्यो मित्रो वायुराकाशः सत्यो मित्रो वायुराकाशः
किं कं कः किं कं कः किं कं तत्सत्यमन्नममृतो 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 जीवो विश्वः जीवो विश्वः जीवो विश्वः कथमस्वयंभू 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 ब्रह्मैतदमृता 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 एष पुरुष एष पुरुषा एष पुरुषा एष भूतानामधिपते एष भूतानामधिपते एष भूतानामधिपते ब्रह्मणः सायुज्यगम् ब्रह्मणः सायुज्यगुं ब्रह्मणः सायुज्यगुं स लोकतामाप्नोति स लोकतामाप्नोति स लोकतामाप्नोति एतासामेव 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 देवतानागम् देवतानागुं देवतानागुं सायुज्यगम् सायुज्यगुं सायुज्यगुं साष्टितागम् साष्टितागुं साष्टितागुं समानलोकतामाप्नोति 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 य एवं वेदेत य एवं वेदेत य एवं वेदेत उपनिषत् उपनिषद् उपनिषद् निधनपतये नमः निधनपतये नमः निधनपतये नमः निधनपदान्तिकाय नमः निधनपदान्तिकाय नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ऊर्ध्वलिङ्गाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्याय नमः
सर्वलिङ्गस्य सर्वलिङ्गज्ञ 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 स्थापयते स्थापयति स्थापयति पाणिमन्त्रं पवित्रम् पाणिमन्त्रं पवित्रं पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जातं प्रपद्यामि सद्यो जातं प्रपद्यामि सद्यो जाताय वै सद्यो जाताय वै सद्यो जाताय वै नमो नमः नमो नमः नमो नमः भवे भवेनाते भवे भवेनादि भवे भवेनादि भवे भवस्व मां भवे भवस्व मां भवे भवस्व मां भवोद्भवाय नमः भवोद्भवाय नमः भवोद्भवाय नमः वामदेवाय नमो वामदेवाय नमो वामदेवाय नमो ज्येष्ठाय नमः ज्येष्ठाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमो श्रेष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमः रुद्राय नमः रुद्राय नमः कालाय नमः कालाय नमः कालाय नमः कलविकरणाय नमो कलविकरणाय नमो कलविकरणाय नमो बलविकरणाय नमो बलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलाय नमो बलाय नमो बलप्रमदनाय नमः बलप्रमदनाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय नमो सर्वभूतदमनाय नमो सर्वभूतदमनाय नमो मनोन्मनाय नमः मनोन्मनाय नमः मनोन्मनाय नमः अघोरेभ्यो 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 घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः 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 सर्वेभ्यः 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 सर्वसर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु नमस्ते अस्तु नमस्ते अस्तु रुद्ररूपेभ्यः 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 तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे तत्पुरुषाय विद्महे महादेवाय धीमहि महादेवाय धीमहि महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तन्नो रुद्रः प्रचोदयात् तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईशानः सर्वविद्यानाम् ईशानः सर्व
ईश्वरः सर्वभूतानाम् ईश्वरः सर्वभूतानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर् ब्रह्माधिपतिर् ब्रह्मणाधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्मा शिवो मे ब्रह्मा शिवो मे ब्रह्मा शिवो मे अस्तु सदा शिवो अस्तु सदा शिवोम् अस्तु सदा शिवोम् नमो हिरण्यवाहवे नमो हिरण्यबाहवे नमो हिरण्यबाहवे हिरण्यवर्णाय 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 हिरण्यरूपाय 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 हिरण्यपतये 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 अम्बिकापतये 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 उमापतये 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 पशुपतये नमो नमः पशुपतये नमो नमः पशुपतये नमो नमः ऋतगं सत्यं ऋतगुं सत्यं ऋतगुं सत्यं परं ब्रह्मा परं ब्रह्मा परं ब्रह्मा पुरुषं कृष्णपिङ्गलम् पुरुषं कृष्णपिङ्गलं पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षम् ऊर्ध्वरेतं विरूपाक्षम् ऊर्ध्वरेतं विरूपाक्षम् विश्वरूपाय वै विश्वरूपाय वै विश्वरूपाय वै नमो नमः नमो नमः नमो नमः सर्वो वै सर्वो वै सर्वो वै रुद्रस्तस्मै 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 रुद्राय नमो अस्तु रुद्राय नमो अस्तु रुद्राय नमो अस्तु पुरुषो वै पुरुषो वै पुरुषो वै रुद्रसन्महो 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 नमो नमः नमो नमः नमो नमः विश्वं भूतं विश्वं भूतं विश्वं भूतं भुवनं चित्रं भुवनं चित्रं भुवनं चित्रं बहुधा जातं बहुधा जातं बहुधा जातं जायमानं च यत् जायमानं च यत् जायमानं च यत् सर्वो ह्येषा सर्वो ह्येषा सर्वो ह्येषा रुद्रस्तस्मै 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 रुद्राय नमो अस्तु रुद्राय नमो अस्तु रुद्राय नमो अस्तु तद्रुद्राय प्रचेदसे कद्रुद्राय प्रचेतसे कद्रुद्राय प्रचेतसे निष्टमाय तव्यसे मीडुष्टमाय तव्यसे मीडुष्टमाय तव्यसे ओचे मसन्तमगुं हृदे ओचे मसन्तमगुं हृदे ओचे मसन्तमगुं हृदे सर्वह्येष रुद्रस्तस्मै सर्व
ह्येष रुद्रस्तस्मै सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय नमो अस्तु रुद्राय नमो अस्तु यस्य वै कङ्कत्यग्नि होत्र हवने होत्र हवनि भवति प्रत्ये वास्या हृदय तिष्ठन्त्यधो प्रतिष्ठित्यै कृणुष्व पाजा इति पञ्च आदितिर्देवा गन्धर्वा मनुष्या पितरो असुरा तेषागं सर्वभूतानां माता मेदिनी महता महीसावित्री गायत्री जगद्युर्वी पृथ्वी बहुला विश्वाभूता कथमाकाया सा सत्येत्यमृतेति वसिष्ठः आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणवा आपः बसव आपो अन्नमापो अमृतमापः सम्राडापो विराडापस्वराडापः छन्दागस्यापो ज्योतिगस्यापो यजोगस्यापा सत्यमापा
सत्यमापा सर्वा देवता आपो सर्वा देवता आपो सर्वा देवता आपो भूर्भुवस्सुवराप ॐ भूर्भुवस्सुवराप ॐ भूर्भुवस्सुवराप